यस पूर्वज में ना अभिजात देवाज्ञय मध्यमधन वादा मसंदो मस्यासी इधर चमत्कृ वृश्माय जस शरत तभी सप्तस्यादं बढ़िया इस अब्द समीतक्रुदा देवाज्ञय क्या मध्यमधन बाना आवत नम बुरजंबर

पश्चात् पूर्णिमतोपुरः यत्पुरुषेन हिजा देवायज्ञमदं वदान् वसन्दो अस्याजं ग्रीष्म यश्च तीवायज्ञाना सवत्नं गुरुसं भजं तं यज्ञं वरीषु प्रौक्षण्य तेन सेवा अजयन्त राज्यार्जेश्वरे स्मापद्मं भूजम्बन् सं यज्ञं बहिषि प्रोक्षन् कुविदञ्जातमग्रदः तेन सेवा आविदन्तरिक्षं समवर्तदा